अनघादेवी अष्टोत्तरशतनामस्तोत्रम् अनघायै महादेव्यै महालक्ष्म्यै नमो नमः अनघस्वामिपत्न्यै चायोगे नमो नमः त्रिविदागविदारिण्यै त्रिगुणायै नमो नमः अष्टपुत्रकुटुम्बिन्यै सिद्धसेव्यपदे नमः आत्रेयगृहदीपायै विनीतायै नमो नमः प्रीतिदायै मनोज्ञायै नमो नमः योगशक्तिस्वरूपिण्यै योगातीतहृदये नमः भर्तृशुश्रूषनोत्कायै मतिमत्यै नमो नमः तापत्रयनुदे नमः चित्रासनोपविष्टायै पद्मासनयुजे नमः रत्नाङ्गुलीयकलसत्पदाङ्गुल्यै नमो नमः पद्मगर्भोपमानाङ्ग्रीतलायै च नमो नमः हरित्रांशत्प्रदापादायै मञ्जीरकलचत्रवे शुचिवल्कलधारिण्यै काञ्चीदामयुजे नमः गले माङ्गल्यसूत्रायै ग्रैवेयालीद्रुते नमः क्वनत्कङ्कणयुक्तायै पुष्पालं कृतये नमः अभीति हस्तायै अभीतिमुद्राहस्तायै भोजत्रुते नमः ताटङ्कयुगतिप्रायै नानारत्नसुदीप्तये ज्ञानस्थिराक्षैफालांशत्तिलकायै नमो नमः मूर्धा नमः भद्राज्ञापालनायै च नानावेशद्रुते नमः पञ्चपर्वान्विता विद्यारूपिकायै नमो नमः सर्वावरणशीलायै स्वबलावृतवेधसे विष्णुपत्न्यैवेदमात्रे वेदामात्रे सङ्खदृते नमः मन्दहासमनुज्ञायै मन्त्रतत्त्वविदे नमः दत्तपार्श्वनिवासायै रेणुकेष्टकृते नमः मुखनिः श्रुतशेम्पाभत्रयी दीप्त्यै नमो नमः विधातृवेदसन्धात्र्यै सृष्टिशक्यै नमो नमः शान्तिलक्ष्म्यै गायिकायै ब्राह्मण्यै च नमो नमः योगचर्यारतायै चानर्तिकायै नमो नमः दत्तवामांकसंस्ताय जगदिष्टकृते नमः शुभायै चारुसर्वाङ्ग्यै चन्द्रास्यायै नमो नमः दुर्मानसक्षोभकर्त्यै साधुहृच्छान्तये नमः सर्वान्तःसंस्थितायै च सर्वान्तर्गतये नमः पादस्थितायै पद्मायै गृहदायै नमो नमः शक्तिस्थितायै सरत्नावस्त्रदायै नमो नमः गुह्यस्थानस्थितायै च पत्नीदायै नमो नमः क्रोडस्थायै पुत्रदायै कृते नमः हृद्गतायै सर्वकामापूरणाय नमो नमः कण्ठस्थितायै हारादिभूषादात्र्यै नमो नमः बन्धुसंयोगादायिकायै नमो नमः मिष्टान्नदायै वाक्शक्तिदायै ब्राह्म्यै नमो नमः आज्ञाबलप्रदात्र्यै च सर्वैश्वर्यकृते नमः मुखस्थितायै कविताशक्तिदायै नमो नमः शिरोगतायै कत्रै रौद्रै नमो नमः जम्भासुरविदायिन्यै जम्भवं सहृते नमः दत्ताङ्कसंस्थितायै च वैष्णव्यै च नमो नमः इन्द्रराज्यप्रदायिन्यै देवप्रीतिकृते नमः त्मजदात्र्यैचालोकमात्रे नमो नमः धर्मकीर्ति शास्त्रमात्रे नमो नमः भार्गवक्षिप्रतुष्टायै कालत्रयविदे नमः कार्तवीर्यव्रतप्रीतामतये सुये नमः कार्तवीर्यप्रसन्नायै स कृते नमः इत्येव इत्येवमनघादेव्या दत्तपत्न्या मनोहरम् वेदान्तप्रतिपाद्याया नाम्नामष्टोत्तरं शतम् इति श्री अनगादेवी अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्